शब्दरूपं नादबिन्दु नमाम्यहम्। शब्दो जायते निःशब्दात् नादो भूत्वा विलीयते स्वरनादबिन्दुयुक्तम् आकाशन्नादरूपकम्। ह्री शब्द ब्रह्मणे नमः। ॐ खं ह्रीं श्रीं खे खाय नमः। शून्ये शून्यं श्रुतिं प्राप्य स्वयं नादो वदत्यहो। गगनसंगे मम देह विलीनः स्फुटः शब्दवत्। नाहं देहः नाहं चिन्मात्रं नाहं यज्ञ नाहं मन्त्रः। नादमेव निरन्तरं शब्दरूपं चिदाकाशम्। हि स्वदीर्घमपि त्यक्त्वा मौनमेव स्वधर्मवत्। त्रिकण्ठे भूर्जलीला स्वरन दृग्भास्वरा तथा। जगदाकाशदृश्योन्मेषे शून्यमपि स्वराभिभूतम्। वक्त्रविहङ्गसन्धिनाद घटशब्दार्कवल्लरी। खं खं खे खाय स्वाहा किकिं कुं का किकिं कुं का।